ॐ ॐ श्री गुरुभ्यो नमः। श्रीकृष्णाय परमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनाथजुष्टमस्वर्गम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वच्युपपद्यते श्रुत्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं पक्षमपीह लोके हत्वार्थकामांस्तु कुरुनिहैव पुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः ते स्थिता प्रमुख्येतात्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसु मूढचेताः निश्चयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्यमृतं राज्यं सुराणामपि चाधिपत्यम् न हि संजय उवाच एवमुक्त्वा हृषीकेशः गुडाकेशः परं तपः न योत्स्यैति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच श्रीभगवानुवाच अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे कथासु न कथासु च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनातिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायनो नित्याः तांसि तिक्षस्व भारत यं हि न व्यतयन्ते ते पुरुषं पुरुषस्सभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते न सतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः. Very good. Nice, Isha. So nicely you told. Okay, keep it up.